औषधे चिंत भोजने च शयने शयनेदमनाभम च विवाहे च प्रजापति युद्धे चक्रधर प्रवासे प्रवासेविक्रमं नारायण तनुत्यागे श्रीधरम प्रियसङ्घमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलशायिनं जलमध्येवराहं च पर्वते रघुनन्दनम् गमनेवामनं चैव सर्वकार्येषु माधवम् षोडशैतानि नामानि प्रातरुत्तायः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते सर्वपापविनिर्मुक्तो महियते सर्व पाप विनिर्मुक्तो विष्णु लोके महियते